गणेशभुजङ्गस्तोत्रम् रणक्षुद्रघण्टानिनादाभिरा चलताण्डवो दण्डवत् पद्मतालं लसत्तुन्दिलाङ्गोपरि व्याळहारं गणाति पुरचुण्डदण्डोल्लसद्बीजपुरं गणदर्पसौगन्ध्यलोलालिबालं गणातिसमीशानसूनुं तमिडे प्रकाशज्जपा गणाधिसमीशानसूनुं तमीडे। विचित्रस्फुरद्रत्नमाला किरीटं किरीटो लसच्चन्द्ररेखा विभूषं विभूषैकभूषं भवध्वं सहेतुं गणाधीशमीशानसूनुं तमीडे। ुदं च भुजावल्लरीदृश्यमूलो चलद्ब्रूलता विभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरैसेव्यमानं गणाधिसमीशानसोनुं तमीडे कृपा कृपाकोमलोदा गणातिसमीशानसोनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातितमानन्दमाकारशून्यं परं पारमोङ्कार नाय गर्भं वदन्ति प्रगल् न्द्राय शान्ताय तुभ्यं नमो विश्वकर्त्रे च हर्त्रे च तुभ्यं नन्तलीलाय कैवल्यभासे नमो सूनो इमं सुस्तवं प्रातरुद्धाय भक्त्या स्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिद्धिं दिवाचो गणेशे विभौ दुर्लभं किं प्रसन्ने इति गणेशभुजङ्गस्तोत्रं सम्पूर्णम्